भक्तगणों, भगवान विष्णु जो सृष्टि के पालनकर्ता और धर्म के रक्षक हैं, उनके इस दिव्य मंत्र का जाप जीवन के हर संकट, दुख और बाधा को दूर करने वाला माना गया है। यह मंत्र केवल भक्ति का प्रतीक नहीं, बल्कि आध्यात्मिक ऊर्जा का स्रोत है, जो साधक के मन, शरीर और आत्मा को संतुलित करता है। यह मंत्र वैष्णव परंपरा का मूल है, जो भगवान विष्णु और उनके अवतारों, विशेषतः श्री कृष्ण के प्रति पूर्ण समर्पण की भावना का प्रतीक है। इस मंत्र का सबसे प्रमुख लाभ यही है कि यह जीवन के हर संकट का नाश करता है, चाहे वह आर्थिक संकट हो, स्वास्थ्य की समस्या, नौकरी में अड़चन या पारिवारिक विवाद। विष्णु जी के इस नाम का जाप करने से सभी बाधाएं धीरे धीरे समाप्त होने लगती हैं। वर्तमान युग में मानसिक अशांति, तनाव और चिंता हर व्यक्ति को प्रभावित करती है। विष्णु मंत्र का नियमित जाप करने से मन शांत होता है, विचारों में स्पष्टता आती है और व्यक्ति सकारात्मक दृष्टिकोण से जीवन को देखने लगता है। भक्ति और ध्वनि तरंगों के प्रभाव से शरीर में सकारात्मक कंपन उत्पन्न होते हैं। यह कंपन न केवल मानसिक बल्कि शारीरिक रूप से भी लाभदायक होते हैं। नियमित जाप से हृदय, मन और शरीर की ऊर्जा संतुलित रहती है, जिससे रोगों से रक्षा होती है। मंत्र जप का सबसे उत्तम समय प्रातः काल ब्रह्म मुहूर्त सुबह 4 से 6 बजे माना गया है। इस समय वातावरण शांत और ऊर्जावान होता है। यदि संभव न हो तो शाम के समय सूर्यास्त के बाद भी जप किया जा सकता है। स्थान पवित्र, शांत और स्वच्छ होना चाहिए। घर के मंदिर, नदी किनारे या विष्णु मंदिर का वातावरण सर्वोत्तम माना गया है। रुद्राक्ष, तुलसी या स्फटिक की माला से जप करना सर्वोत्तम माना गया है। माला में 108 मनके होते हैं। प्रत्येक मनका भगवान के एक नाम या स्वरूप का प्रतीक है। माला को दाहिने हाथ में रखकर अंगूठे और मध्यम उंगली से चलाना चाहिए। दैनिक रूप से कम 108 बार मंत्र का जप करना शुभ होता है। यदि संकट बहुत बड़ा हो तो प्रतिदिन 1008 बार जप करने से शीघ्र फल मिलता है। निरंतर 21 दिन या 40 दिन तक जप करने से अद्भुत परिणाम प्राप्त होते हैं। अनेक साधक यह बताते हैं कि जब वे निरंतर 40 दिनों तक इस विशेष मंत्र का जाप करते हैं तो उनके जीवन में आश्चर्यजनक परिवर्तन देखने को मिलते हैं। कुछ को अचानक आर्थिक राहत मिलती है, कुछ के पुराने विवाद सुलझ जाते हैं और कुछ को जीवन में अद्भुत शांति का अनुभव होता है। यह सब इसलिए होता है क्योंकि मंत्र केवल शब्द नहीं बल्कि एक दैवीय आवृत्ति है जो ब्रह्मांड की ऊर्जा से जुड़ती है। जब साधक इस आवृत्ति के साथ तालमेल बैठाता है तो उसका जीवन संतुलित और आनंदमय बन जाता है। ओम श्री महाविष्णवे नमः। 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 ओम। महाविष्णवे नमः। ॐ श्री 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 महाविष्णवे नमः।